जय श्रीमन्नारायण। उत्तर अमेरिकायाम् अर्कन्सा नगरे बेण्टन्विल् क्षेत्रे स्थित श्रीरामानुजदास श्रीमन् वेणुगोपालमहोदयः भगवद्गीतायाः भाष्यं दत्तवान्। इदानीं तस्य भाष्यं संस्कृतभाषायां शृण्वन्तु। नवमोऽध्यायः राजविद्या राजगुह्ययोगः। षष्ठः श्लोकः। यथा आकाशस्थितो नित्यं वायुः सर्वत्र गो महान् तथा सर्वाणि भूतानि मत्स्थानीति उपधारय। गीताचार्यः श्रीकृष्ण परमात्मा सार्जुनम् अस्मान् सर्वान् राजविद्या राजगुह्ययोगं शिक्षयति। परमात्मा वदति, अर्जुन, वायुः नित्यम् आकाशस्थितः सर्वगः भवति। वायुः कस्मिन् आधारितो अस्ति इति त्वं जानासि वा? वायुः मयि एव आश्रितो अस्ति अर्जुन। वायुः आकाशे सर्वत्र निर्विघ्नं गन्तुं शक्नोति। तत् कथं भवति? मयि आश्रितः भवति, अतः वायुः आकाशे चरति। परन्तु मां तत्र द्रष्टुं शक्नोषि वा? न, यतः अहम् अदृश्यः अस्मि। एवमेव जीवभूताः मयि आश्रिताः भवन्ति, परन्तु ते न जानन्ति यत् अहमेव सम्पूर्णसृजनं धारयामि इति। एवं श्रीकृष्णपरमात्मा अत्र घोषयति यत् जगतः सृजनं पालनं सर्वेपि तस्य सङ्कल्पमात्रेण भवति, तथा सर्वे जीवभूताः तस्य वशे एव भवन्ति इति। अस्माकं स्वभावः उत अन्तर्जबुद्धिः अपि श्रीमन्नारायणस्य सङ्कल्पमात्रेण एव भवति इति जानन्तः वयं सर्वे श्रीमन्नारायणे एव आश्रिताः स्मः इति स्मरन्तः जीवनं सार्थकं भवितुं श्रीकृष्णपरमात्मनः शरणं प्राप्तुं प्रयत्नं कुर्वन्तः श्रीकृष्णपरमात्मनः वचनानि अनुसरामः। यदाकाशस्थितो नित्यं वायुः सर्वत्र गो महान् तथा सर्वाणि भूतानि मत्स्थानीति उपधारय। श्रीमन्नारायण करिष्ये वचनं तव। श्रीमद्भगवद्गीतायाः सारांशः, अष्टप्रतिज्ञाः च। श्रीकृष्णपरमात्मना भगवद्गीतायाः 18 अध्याये 65 श्लोकात् 70 श्लोकेषु 8 विषयाः गीतायाः सारांशरूपेण उक्ताः सन्ति। श्रीकृष्णः वदति, एतेषाम् 8 विषयाणाम् अनुसारिणः एव मम प्रियाः, अहं तान् सर्वथा रक्षिष्यामि इति। श्रीकृष्णपरमात्मनः सम्पूर्णां भगवद्गीतां श्रुत्वा अर्जुनः वदति यत् करिष्ये वचनं तव इत्युक्ते, हे कृष्ण, भवान् यथा वदति तथैव करिष्यामि। अत एव श्रीकृष्णः सर्वविधसाफल्येन जयेन च अर्जुनम् अनुगृहीतवान् अस्ति। वयमपि एतान् 8 विषयान् अनुसरेम इति प्रतिज्ञां कुर्मः। अस्य वचनस्य अपेक्षया अन्य पूजा तपः यज्ञः किमपि नास्ति एव। एताः 8 प्रतिज्ञाः स्वमनसि हृदये च धारयन्तु। एतया प्रतिज्ञया श्रीकृष्णस्य प्रीतं मुखं वयं पश्येम। इदानीम्
अस्माकम् अष्टप्रतिज्ञाः। भो श्रीमन्नारायण, यथा सूचितं भवता अहं सदा भवन्तं ध्यायामि। भो श्रीमन्नारायण, यथा उपदिष्टं भवता अहं सदा भक्तो भवामि। भो श्रीमन्नारायण, भवान् यावत् तृप्तिः भवेत् तावत् भवन्तं सेविष्ये। भो श्रीमन्नारायण, मम महती विश्वासः यत् अहं भवतः भक्तोऽस्मि। बद्धाञ्जलि भूत्वा भवन्तं सदा वन्दे। भो श्रीमन्नारायण, अहं भवतः वचनानि स्मरामि। मामेकं शरणं व्रज। भो श्रीमन्नारायण, भवतः चरणे एव आगतोऽस्मि। भो श्रीमन्नारायण, पुनः स्मरामि भवतः वचनं, मा शुच। अहं कदापि न दुःखो भवामि। भो श्रीमन्नारायण, श्रीमद्भगवद्गीताम् अस्मभ्यं दत्त्वा अस्मान् सर्वान् अनुग्रहीतवान् अस्ति। प्रतिदिनं भगवद्गीतायाः एकं श्लोकं वा शृणोमि उत वदामि इति प्रतिज्ञां करिष्ये। भो श्रीमन्नारायण, सर्वेभ्यः मानवेभ्यः भगवद्गीता भवता अनुगृहीता अस्ति। अज्ञातेभ्यः जनेभ्यः अपि एतां भगवद्गीतां नेतुं यतिष्ये। भो श्रीमन्नारायण, यथा भवता उक्तं तथा करिष्ये। यथा भवतः इच्छा तथैव आचरणं करिष्ये। भवतः एव सेवां करिष्ये। यदि एवं श्रीमन्नारायणस्य वचनं पालयेम तर्हि तदेव प्रत्येकस्य पूजा भविष्यति। पूर्णविश्वासेन पुनः प्रतिज्ञां कुर्मः। भो श्रीमन्नारायण, करिष्ये वचनं तव। यथा आकाशस्थितो नित्यं वायुः सर्वत्र गो महान् तथा सर्वाणि भूतानि मत्स्थानीति उपधारय। यदाकाशस्थितो नित्यं वायुः सर्वत्र गो महान् तथा सर्वाणि भूतानि मत्स्थानीति उपधारय। श्रीमन्नारायण, करिष्ये वचनं तव।